ॐ नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ॐ नमो अर्हते भगवते श्रीमते प्रक्षिणाशेषदोषकल्मषाय दिव्यतेजो मूर्ति नमः। श्री चंद्रप्रभतीर्थंकर परमजनदेवाय शांतिनाथाय शांतिकराय सर्वपापप्रणाशनाय सर्वविघ्नविनाशनाय सर्वरोगोपसर्गविनाशनाय सर्वपरकृतक्षुद्रोपद्रविनाशनाय सर्वक्षामडामरविनाशनाय ॐ रां ह्रीं ह्रूं रां ह्रः सियावसा श्रीक्षेत्रार्तिपुर दिगंबर जैन मठस्य समस्तभक्तवृन्दानां दानदातारस्य अत्र क्षेत्रस्य मम सर्वशान्तिं कुरु तुष्टिं कुरु पुष्टिं कुरु सकल आरोग्य ऐश्वर्याभिवृद्धिं कुरु स्वाहा। सम्पूजकानां प्रतिपालकानां यतीन्द्रसामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र। ॐ शान्तिः ॐ शान्तिः। मङ्गलं भूयात् स्वाहा।